प्रार्थनाश्लोकं कोऽपि वदति वा? अहं वदति महोदय। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ धन्यवादः महोदय। धन्यवादः। गतसप्ताहे वयं किं पठितवन्तः? कुमति च समासे असमासे समस्तपदं संयुक्तपदं समस्तपदम् इत्युक्ते वदतु, क्षम्यताम्। सुबन्तं प्लस सुबन्तं and संयुक्तपदे सुबन्तं प्लस तिङन्तं. Bhagini, one doubt is there. Actually, 22 upasargas are there. You told that Nimitta Varna is there in only 5 this thing. So, Natvam will be there. But I was just going through pra, para, nir, dur, pari that you told. But prati, in the prati also ref is there. Yeah, but in prati we have the ta, na, ti, takara. Okay. Ta is a vyavadhayaka varna. Vyavadhayaka varna, right. Yeah. Tathadadhana. Okay, thank you. Upasarga. But this samasa asamasa, kindly explain once again. It was not very clear. Samasa ityukte a combination of two subantas, Mahodaya. So we'll be combining, for example, now in here itself we saw, right, prayogaha nayanam. So nayanam is a subanta padam. So pra is also a subanta padam. So pranayanam iti bhavati. Samasta padam is just combining two nouns. That's it. So you can make any big name as much as you want. Like you can combine 10 words or 20 words, any number of words. So it becomes a samasa. We have no Sitapati, Ganapati. All these are samasas only. So Ganaha and Patihi put together, it becomes Ganapati. Like that, Sita plus Patihi put together, it becomes Sitapati. So samasa is just one name, combination of various names. That is samasa. 1 minute.
So last week we saw about the upasarga, samase, asamase api. एकनिमिषम्. तत्र वयं सकण्डपदस्य विषये पठितवन्तः. सकण्डपदम् इत्युक्ते समासः अपि भवति, तत्र संयुक्तपदमपि तत्र भवति. And it is little slow. अस्तु. So कति उपसर्गाः सन्ति? कति उपसर्गाः सन्ति? 22. द्वाविंशत्. द्वाविंशतिः उपसर्गाः सन्ति. तेषु केवलं 5 उपसर्गेषु एव रेपः अस्ति, निमित्तवर्णः रेपः अस्ति. अन्य निमित्तवर्णाः किमपि नास्ति, अतः केवलं रेपः एव अस्ति, 5 उपसर्गेषु एव अस्ति. कोऽपि पठति वा? उपसर्गा दशमासे पि णोपदेशस्य प्र परा निर दुर परि अनेन सूत्रेण यस्मिन् उपसर्गे णत्वस्य निमित्तम् अस्ति अपि च धातौ औपदेशिकावस्थायां णकारः अस्ति, तत्र णत्वं भविष्यति समासे असमासे अपि. उपसर्गः प्लस धातुः. उपसर्गे रेप् भवति, कार्यं णत्वं भवति. धातौ णत्वं कुत्र भवति समासे असमासे? अस्तु, धन्यवादः महोदय. सो उपसर्गः योगः धातुः. समासः इत्युक्ते तत्र पूर्वपदमपि भवति, उत्तरपदमपि भवति. अतः उपसर्गः पूर्वपदं, धातुः उत्तरपदम्. अतः सर्वदा वयं केवलं पूर्वपदे अत्र उपसर्गे निमित्तवर्णः अस्ति वा इति द्रष्टव्यम्. उपसर्गे णत्वस्य निमित्तवर्णः अस्ति वा? निमित्तवर्णः इत्युक्ते केवलं रेपः एव, अतः रेपः अस्ति वा इति पश्यतु. तदनन्तरं धातु, तत्र धातौ एव णत्वस्य कार्यं भवति. इदानीं पश्यामः, धातौ णत्वं कुत्र भवति समासे असमासे? अत्र धातोः प्रारम्भे विद्यमानस्य नकारस्य एव णत्वं भवति. केवलं प्रारम्भे, मध्ये कुत्रापि नकारः अस्ति चेत् तत्र णत्वं न भवति. धातौ एतादृशमेव प्रारम्भे, only the first letter of a dhatu is a nakara, तत्र एव णत्वं भवति, नो चेत् णत्वं न भवति. अत्र समासे आदौ पश्यामः, नि इति धातुः अस्ति, तस्य प्रथमः वर्णः नकारः. तत्र प्रयोगः नि, वयं लुडन्तं रूपं स्वीकुर्मः. लुडन्तं रूपं नयनं, नि इत्यस्य लुडन्तं रूपं नयनम्. अतः प्रयोगः नयनं किं भवति इत्युक्ते प्राणायनम् इति भवति. एकनिमिषं, प्राणायनम् इति भवति. असमासे इत्युक्ते किं? केवलं उपसर्गः योगः लकाररूपं, किमपि लकाररूपं.
तत्र केवलं संयोगः एव भवति। अतः एतदेव समस्तपदं प्राणायनम् इति समस्तपदं भवति, अतः समासे इति अस्ति। प्राणयति इति संयुक्तपदं। संयुक्तपदम् इत्युक्ते केवलं सुबन्तं योगः धातुरूपं। तत्र लट्लकाररूपं नी इत्यस्य लट्लकाररूपं नयति, अतः उपसर्गः योगः नयति प्राणयति इति भवति। तत्र यदा उपदेशे धातूनां मूलधातवः नकारादयः सन्ति तदा एव णत्वं भवति। अतः तत्र विषयद्वयमस्ति। आदौ तत्र धातुः रूपं नकारादयः वा दन्तव्य नकारादयः वा इति पश्यतु। तदनन्तरं मूलधातु इत्युक्ते नी इत्यस्य मूलधातु नी। अत्र अष्टाध्याय्यां पश्यामः चेत् सर्वेषु धातुषु मूलधातुः इत्यपि अस्ति। एकनिमिषम्। अत्र धातुपाठः गत्वा वयं पश्यामः चेत् तत्र भू इति अस्ति। भू सत्तायां मूलधातुः भू एव तत्र। एद् इत्युक्ते एध वृद्धौ, तत्र एतदेव मूलधातुः। तादृशं वयं नी धातुः पश्यामः चेत् नी एतदेव मूलधातुः। अतः अत्र धातुरूपं किमपि लकाररूपं नकारादयः वा इति पश्यतु। नकारादयः इत्युक्ते दन्तव्य नकारादयः वा इति पश्यतु। तदनन्तरं मूलधातुः किं तदपि द्रष्टव्यं। तत्र मूलधातुः नकारादयः वा टट्टडाडन मूर्धन्य नकारादयः वा इति पश्यन्तु। तदनन्तरम् एव णत्वं भवति। तेषु धातुषु एव णत्वं भवति। यस्य मूलधातुः प्रथमः वर्णः नकारः मूर्धन्य नकारः, तेषु धातुषु एव णत्वं भवति, अन्येषु धातुषु न। वयम् इदानीं पश्यामः। एकनिमिषं। किमपि संशयः अस्ति वा? अस्तु। अतः इदानीं वयम् उदाहरणं पश्यामः, स्पष्टं भवति। अतः मूलधातुः इत्युक्ते नी इत्यस्य मूलधातुः नी। मूलधातुः नकारादयः। तत्र णकारः एव प्रथमः वर्णः, अतः नकारादयः इति उच्यन्ते। अत्र नकारादिधातवः ये सर्वे धातुषु अपि मूलधातुः किम् इति वयं पश्यामः चेत् तत्र मूर्धन्य नकारः एव प्रथमः वर्णः। अतः तेषु धातुषु एव णत्वं भवति। अन्येषु धातुषु तत्र मूर्धन्य नकारः प्रथमः वर्णः नास्ति चेत् तत्र णत्वं न भवति। वयं कथं ज्ञातुं शक्नुमः ये धातुषु मूलधातवः नकारादयः इति? अत्र अष्टाध्यायी गच्छतु। धातुपाठे एड फिल्टर्स् मध्ये उपदेशः इति भवति। तत्र शोपदेशः नोपदेशः इति भवति। तत्र वयं गत्वा द्रष्टुं शक्नुमः ये धातवः नकारादयः इति। अतः आदौ किं कुर्वन्तु? एकनिमिषम्। अत्र अष्टाध्यायी गत्वा धातुपाठः, तदनन्तरम् एड फिल्टर्स् इति अस्ति किल, तत्र नुदन्तु। तदनन्तरम् उपदेशः इति अस्ति। तत्र शोपदेशः नोपदेशः इति अस्ति। तत्र नोपदेशः तत्र 35 धातवः एव नकारादयः धातवः। येषु धातुषु एव णत्वं भवति। अत्र पश्यन्तु,
नद् इत्युक्ते तत्रापि नकारः मूर्धन्य नकारः एव प्रथमः वर्णः निन्द् तत्रापि तादृशमेव अतः एतेषु सर्वेषु धातुषु मूलधातुः तस्य प्रथमः वर्णः मूर्धन्य नकारः वा इति पश्यन्तु तत्र केवलं मूर्धन्य नकारः एव प्रथमः अस्ति वर्णः अस्ति चेत् तेषु धातुषु एव नत्वं भवति अतः आदौ लकाररूपं दन्तव्य नकारादयः वा किमर्थं चेत् वयं सर्वे केवलं लकाररूपमेव जानीमः किल नो चेत् धातुः इत्युक्ते नि मूलधातुः किम् इति ज्ञानं सर्वेषु नास्ति वयं सर्वे नम् धातुः जानीमः नुद् धातुः जानीमः किन्तु नुद् इत्यस्य मूलधातुः किं नुदन् प्रेरणे तत्र नुदन् एव तस्य मूलधातुः तादृशमेव नद् नदं भाषायां तत्रापि नदम् एव मूलधातुः वयं केवलं नद् जानीमः नब् जानीमः नुद् जानीमः किन्तु तेषां मूलधातुः किं तेषां मूलधातवः के इति वयं न जानीमः अतः एव अहं वदामि आदौ धातुः दन्तव्य नकारादयः वा इति पश्यन्तु तदनन्तरं मूलधातुः मूर्धन्य नकारादयः वा इति पश्यन्तु तदनन्तरम् एव वयं ज्ञातुं शक्नुमः तत्र नत्वं भवति वा न वा इति तादृशं 35 धातवः सन्ति येषु धातुषु तेषु धातुषु एव नत्वं भवति अन्येषु धातुषु न अतः अत्र नी इति धातुः तस्य मूलधातुः नकारादयः तादृशमेव नम् अपि नक् नुद् ये सर्वे धातवः धातुषु नत्वं भवति किन्तु सर्वे धातवः धातुषु मूलधातवः मूर्धन्य नकारादयः न भवति केषु धातुषु तादृशं धातवः 8 धातवः सन्ति ये सर्वे नकारादयः मूर्धन्य नकारादयः न दन्तव्य नकारादयः किन्तु वयं किं दृष्टवन्तः 35 धातुषु किञ्चित् मम नेट्वर्क् मन्दमस्ति अत्र 35 धातुषु नकारादिधातवः नकार मूर्धन्य नकारादिधातवः किन्तु 8 धातवः सन्ति तत्र दन्तव्य नकारादयः एव ते सर्वे दन्तव्य नकारादयः अतः तेषु नत्वं न भवति यद्यपि तत्र निमित्तवर्णः अस्ति तथापि तेषां मूलधातुः किम् इति वयं पश्यामः चेत् तत्र प्रथमः वर्णः मूलधातुषु मूर्धन्य नकारः नास्ति अतः तेषु नत्वं न भवति अत्र पश्यतु नृत् वयं सर्वे जानीमः तस्य मूलधातुः नृति इति अस्ति तत्र प्रथमः वर्णः मूर्धन्य नकारः नास्ति दन्तव्य नकारः एव अस्ति अतः तत्र नत्वं न भवति तादृशमेव नर्द् तत्रापि मूलधातुः प्रथमः वर्णः दन्तव्य नकारः अतः तत्रापि नत्वं न भवति अत्र उपसर्गे निमित्तवर्णः अस्ति किन्तु मूलधातुः मूलधातौ वयं पश्यामः चेत् प्रथमः वर्णः मूर्धन्य नकारः नास्ति मूर्धन्य नकारः अत्र अस्ति चेदेव नत्वं भवति नो चेत् नत्वं न भवति किमपि संशयः अस्ति वा एतावता किमपि संशयः अस्ति चेत् पृच्छन्तु अस्तु प्रशान्त् महोदय किमपि किं महोदय like only in these 8 cases like
Mahoday, Natvam. your voice is not clearly audible. Okay. What Like is it? only these eight in these 8 cases, Natvam won't be there then. No, for these dhatus, natvam will not happen. The reason could you explain again? Like you Chaitra said, Mahoday, अत्र केवलं मूलधातुः किम् इति पश्यतु. सर्वेषु धातुषु तत्र किम् अस्ति, मूलधातुः इति एकः विषयः अस्ति किल. एकनिमिषम्. अत्र अष्टाध्यायी तत्र वयं पश्यामः चेत् सर्वेषु धातुषु तत्र नद् इति धातुः, तस्य मूलधातुः किम् इत्युक्ते नद एव तस्य मूलधातुः. तत्र किमपि अन्यत् परिवर्तनं भूत्वा एव नद् इति भवति अन्ते. अतः तस्य नद् इत्यस्य मूलधातुः किम् इत्युक्ते नद एव तस्य मूलधातुः. अत्र मूलधातुषु प्रथमः वर्णः मूर्धन्यणकारः अस्ति वा इति पश्यतु. मूर्धन्यणकारः अस्ति चेत् तत्र नत्वं भवति. अत्र नद् इत्यस्य मूलधातुः नद. वयम् इदानीम् एव दृष्टवन्तः नृत् इति धातुः अपि अस्ति, किन्तु तस्य मूलधातुः किं, प्रथमः वर्णः कः इति पश्यन्तु. तत्र केवलं दन्तव्यनकारः एव तस्य प्रथमः वर्णः भवति. अत्र नृत् इति अस्ति, तस्य मूलधातुः नृति इति अस्ति. तत्र प्रथमः वर्णः मूर्धन्यनकारः नास्ति, केवलं दन्तव्यनकारः एव. अतः तत्र नत्वं न भवति. अतः मूलधातुं दृष्ट्वा एव वयं निर्णयं कर्तुं शक्नुमः तत्र नत्वं भवति वा न वा इति. धन्यवादः. इदानीं वयं पश्यामः. एकनिमिषम्. अतः कानिचन उदाहरणानि सन्ति तत्र. अत्र समस्तपदे इत्युक्ते सुबन्तपदं सर्वे अपि कृत् प्रत्ययः एव. यथा तवतु ये सर्वे कृत् प्रत्ययः, तादृशं ये सर्वे अपि कृत् प्रत्ययः एव, प्रत्ययः एव. ल्युट् इति अपि एकः कृत् प्रत्ययः. तत्र अयन इति तस्य प्रत्ययः. अतः तस्य सर्वदा ल्युडन्तं नपुंसकलिङ्गं रूपे एव भवति. अतः नयनम् इति भवति. नयन इति अयन इति ल्युट् प्रत्ययः, तत् योजयित्वा प्रनयन इति आदौ भवति. तदनन्तरं तस्य लुट् प्रत्यय योजयित्वा सुप्रत्यय अपि योजनीयम्. अतः एव प्रनयनम् इति भवति. नयनम् इति आदौ भवति. तदनन्तरम् उपसर्गः अपि योजनीयं. नत्वं तत्र भवति. किमर्थं नत्वं भवति? तत्र नी धातुः तस्य मूलधातुः किम् इति द्रष्टव्यं. तत्र प्रथमः वर्णः मूर्धन्यणकारः अस्ति चेत् नत्वं भवति तेषु धातुषु. अत्र नी इत्यस्य मूलधातौ तादृशमेव अस्ति, अतः नत्वं भवति. अतः प्रनयनं, तदनन्तरं प्रनयनम् इति भवति. तादृशमेव नुल् इति अपि एकः कृत् प्रत्ययः. तद् योजयित्वा सुप्रत्ययः योजयित्वा एव परिणायकः इति भवति. नम् अपि तत्रापि मूर्धन्यनकारः एव प्रथमः वर्णः भवति मूलधातौ. अतः प्रणम्य. अत्र अष्टाध्यायी गत्वा जस्ट् तत्र पश्यतु किम् अस्ति. नम् इति धातुः अस्ति चेत् तस्य मूलधातुः किम् इति पश्यतु. प्रथमः वर्णः मूर्धन्यनकारः अस्ति वा, तत्र नत्वं भवति. अतः एव तत्र नत्वं प्रनम्य लप् रूपं लबन्तं. प्रयोगः नम् योगः ल्यप्. सो नम्य इति लबन्तरूपं, प्रणम्य इति तत्र नत्वं भवति. तादृशमेव
त प्रत्यये योजयित्वा तत्र परिणब्द इति नत्वमपि भूत्वा एतादृशं रूपं सिद्ध्यति। ये सर्वे अपि कृत् प्रत्ययाः, यथा क्त इति एकः कृत् प्रत्ययः तादृशमेव ये सर्वे अपि। एतादृशं कुत्र भवति? समासे भवति। समासः इत्युक्ते सर्वे अपि तत्र उपसर्गः अपि सुबन्तं, तत्र धातुरूपमपि सुबन्तमेव। धातुरूपम् इति न, किन्तु धातुः योगः कृत् प्रत्ययः योगः सुप्रत्ययः सुबन्तं रूपं सिद्ध्यति, तादृशमेव नयनम् इति सिद्ध्यति। अतः उपसर्गः योगः नयनं प्रणयनम्। संयुक्तपदम् इत्युक्ते आसमासे इति अर्थः। किमर्थं आसमासे? तत्र सुबन्तं नास्ति, एकः एव सुबन्तं पदम्, अन्यत् पदं तत्र तिङन्तपदम्, अतः तिङन्तरूपम्। अतः तत्र केवलं संयुक्तः एव भवति। उपसर्गः योगः नम् धातुः, तस्य लकाररूपं नमति, तत्र प्रणमति इति नत्वं भूत्वा भवति। तादृशमेव तत्रापि परिणमति। किमपि संशयः अस्ति चेत् पृच्छतु। किमपि संशयः अस्ति वा? अतः नत्वं मूलधातुः किम् इति पश्यन्तु। नत्वं तत्र एव भवति। मूलधातुषु तत्र प्रथमः वर्णः मूर्धन्य नकारः वा इति पश्यन्तु। अस्ति चेत् तत्र नत्वं भवति। सामान्यतया नत्वं तत्र भवति। अतः तत्र सोपानानि सन्ति। तत्र किं द्रष्टव्यमादौ? न जानामि किमर्थं नेट्वर्क् स्लो अस्ति इति, क्षम्यताम्। अतः आदौ पश्यतु, अत्र उपसर्गः धातुः अस्ति चेत् किं द्रष्टव्यं? तत्र उपसर्गे निमित्तवर्णः अस्ति वा? निमित्तवर्णः इत्युक्ते केवलं रेपः एव भवति उपसर्गेषु, अतः रेपः अस्ति वा इति पश्यन्तु। तदनन्तरं धातुः, तत्र नकारादयः वा? धातुः इत्युक्ते नम् धातु, नो चेत् नी धातु, किमपि। तस्य मूलधातुः किम् इति अनन्तरं पश्यन्तु। तत्र मूलधातुः नकारादयः सन्ति चेत् तत्र नत्वं नित्यं भवति। अतः त्रीणि सोपानानि सन्ति। आदौ उपसर्गे किम् अस्ति, निमित्तवर्णः अस्ति वा पश्यन्तु। तदनन्तरं धातु, तत्र धातुः इत्युक्ते तत्रापि भागद्वयम् अस्ति। आदौ धातुः धातौ नकारादयः वा इति पश्यतु। तदनन्तरं तस्य मूलधातुः किम् इति पश्यन्तु। तस्य मूलधातुः तत्रापि नकारादयः वा इति पश्यन्तु। कुत्र भेदः अस्ति? धातुषु केवलं दन्तव्य नकारः एव भवति, मूलधातुषु एव मूर्धन्य नकारादयः भवति। अतः द्वयमपि दृष्ट्वा तदनन्तरं एव वयं निर्णयं कर्तुं शक्नुमः तत्र नत्वं भवति वा न वा इति। अतः just don't think always, oh, if we have the dhatu starting with na, naka natvam bhavati iti, tadrisham na. Moola dhatuhu kim, moola dhatuhu kah, kim asti iti pashyantu. Tatra eva mukyah vishayah asti. Ke yada moola dhatau nakaradayah bhavati chedeva tatra natvam bhavati. Tatra nakaradayah dhatuhu nasti chet moola dhatau tatra natvam na bhavati. अतः मूलधातुः मुख्यः विषयः स्मरन्तु। एतेषु किमपि एकः विषयः अपि तत्र न भवति चेत् नत्वं न भवति एव। तत्र धातुः नकारादयः अस्ति किन्तु मूलधातुः नकारादयः नास्ति चेत्, मूर्धन्य नकारादयः नास्ति चेत् तत्र नत्वं न भवति। उदाहरणं तदेव वयं स्वीकुर्मः। प्राणमति इति भवति संयुक्तपदे, समस्तपदे प्र
नयनम् इति भवति। अत्र नी इति तस्य मूलधातुः नकारादयः एव, अतः एव णत्वं भवति। तादृशमेव संयुक्तपदे अपि नम् इति धातुः, तस्य मूलधातुः नमन् इति अस्ति, तत्र नकारः एव प्रथमः वर्णः मूलधातौ, अतः तत्रापि णत्वं भवति। णत्वं कदा न भवति? धातौ प्रारम्भे प्रथमः वर्णः नकारः नास्ति चेत्। इत्युक्ते उदाहरणं प्रकार प्र इति उपसर्गः अस्ति, योगः हन्, तत्र हकारः एव प्रथमः वर्णः, नकारः नास्ति, तत्र णत्वं न भवति, प्रहण्यते एव भवति। यद्यपि तत्र निमित्तवर्णः अस्ति, यद्यपि मध्ये वर्णाः सर्वे अपि अव्यवधायकवर्णाः सन्ति, तदापि तत्र णत्वं न भवति। किमर्थं णत्वं न भवति? अत्र हन् इति धातुः, तत्र नकारादयः नास्ति, नकारादयः नास्ति, हन् इति अस्ति, तत्र नम् इति अस्ति नकारादयः, तत्र नी इति अस्ति नकारादयः, किन्तु हन् प्रथमः वर्णः हकारः एव, नकारः न, अतः णत्वं न भवति। नृत् अपि तादृशमेव, तत्रापि तत्र किम् अस्ति? तत्र मूलधातौ नकारादयः नास्ति, मूर्धन्य नकारादयः नास्ति, अतः तत्र णत्वं न भवति। अतः we have two cases here. So one is with the dhatu that doesn't start with dantavya nakara, and the other dhatu we have the one starting with dantavya nakara, but why it is not eligible for णत्वं to happen? Because the moola dhatu is not nakaradayah, मूर्धन्य नकारः नास्ति तत्र प्रथमः वर्णः, अतः एव तत्र णत्वं न भवति। So तत्रापि पश्यतु, अत्र निमित्तवर्णः रेपः अस्ति, मध्ये ये वर्णाः सन्ति ते सर्वे अपि अव्यवधायकवर्णाः एव, तदापि तत्र णत्वं न भवति। केवलम् एकः एव वर्णः अस्ति, वस्तुतः इकारः एव अस्ति मध्ये, इकारः स्वरः अव्यवधायकवर्णः एव, किन्तु णत्वं न भवति। किमर्थं? तत्र मूलधातुः मूर्धन्य नकारः नास्ति, अतः एव णत्वं न भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु। धातौ प्रारम्भे प्रथमवर्णः नकारः नास्ति, मूलधातु, तत्र मूलधातुः नकारादयः नास्ति, अतः तत्र णत्वं न भवति। But nru is not nakara. नृतिं, तत्र मूलधातुः केवलं दन्तव्य नकारः एव अस्ति किल, मूर्धन्य नकारः नास्ति। अत्र अष्टाध्यायी तत्र पश्यतु, नृत् इति धातुः अस्ति चेत् तस्य मूलधातुः किम् इति पश्यतु। See, we have to look for three conditions. First condition got satisfied there. अत्र उपसर्गः अस्ति वा? अस्ति, उपसर्गः अस्ति, क्षम्यतां, निमित्तवर्णः अस्ति उपसर्गे, परि परि, परि, तत्र रेपः अस्ति, क्षम्यताम् एकनिमिषं, my network is really bad. Let me just reconnect with some other network, Mahodaya. एकनिमिषं, क्षम्यताम्। अस्तु, अत्र वयं पश्यामः चेत् तत्र नृत् धातौ किम् अस्ति इति पश्यतु एकनिमिषम्। अत्र आदौ
उपसर्गे निमित्तवर्णः रेपः, तत्र उपसर्गे परि, तत्र निमित्तवर्णः रेपः अस्ति। अस्ति। तदनन्तरं धातुः नकारादयः वा, धातुः अपि नकारादयः एव, नकारः अस्ति। अस्ति। मूलधातुः नकारादयः वा, मूलधातुः नकारादयः नास्ति। नास्ति, ओके। अतः नत्वं न भवति। So all three conditions should be fulfilled. Yes, all three Then- conditions has to be fulfilled. Then only natvam bhavati. आम्। धन्यवादः। अग्रे सरेम वा? रुक्मिणी महोदय, भवती गन्तुम् इच्छति चेत् गच्छतु। अस्तु, अतः even this network is slow. Oh my god, एकनिमिषम्, क्षम्यता। अतः सूत्रस्य अर्थः किम् इति एकवारं पश्यामः। एकनिमिषम्, I want अस्तु, अत्र सूत्रं किम्? I think the last network was much better. न जानामि किमर्थं मन्दम् अस्ति इति। अत्र उपसर्गाद समासेपि नोपदेशस्य इत्युक्ते अत्र उपसर्गे निमित्तवर्णः अस्ति वा इति पश्यन्तु। समासे अपि णत्वं भवति, असमासे अपि णत्वं भवति। कदा भवति णत्वं? यदा नोपदेशस्य। नोपदेशस्य इत्युक्ते मूलधातुः नकारादयः सन्ति चेत् तदा एव णत्वं भवति। यदा मूलधातवः नकारादयः सन्ति तदा णत्वं भवति। अतः नोपदेशस्य इत्युक्ते किम्? अत्र अष्टाध्यायी गत्वा नोपदेशः इति चिन्वन्तु। पूर्वमेव दर्शितवती किल? तत्र धातुपाठे गत्वा वयं यदा धातुपाठ चिन्मः तत्र एड फिल्टर्स मध्ये गत्वा अत्र उपदेशः इति शीर्षः भवति। तत्रापि शोपदेशः इति अस्ति, नोपदेशः इति अस्ति। अतः नोपदेशस्य इत्युक्ते नकारादयः धातवः, मूलधातु नकारादयः सन्ति चेत् तेषु धातुषु एव णत्वं भवति इति अर्थः। अतः तत्र नोपदेशः इत्युक्ते तत्र केवलं 35 धातवः सन्ति, तेषु धातुषु एव नकारः प्रथमः वर्णः भवति, मूर्धन्य नकारः प्रथमः वर्णः भवति। अतः णत्वं तेषु धातुषु एव भवति इति अर्थः। अवगतं वा नोपदेशस्य इत्युक्ते किम् इति? किमपि संशयः अस्ति चेत् पृच्छन्तु। एतस्य सूत्रस्य विषये तावदेव। अतः मूलधातुः एव मुख्यः विषयः एतस्मिन् सूत्रे। अतः स्मरन्तु, 3 सोपानानि सन्ति। अत्र सर्वे अपि सन्ति चेदेव तत्र उपसर्गे अपि निमित्तवर्णः अस्ति, धातुः अपि नकारादयः अस्ति, मूलधातुः अपि नकारादयः अस्ति चेदेव
नत्वं भवति नित्यं विकल्पेन न नित्यं भवति नत्वम् अन्यत् सूत्रं network either too fast or too अस्तु अन्यत् सूत्रम् अस्ति वा निंस निक्ष निन्दाम् अत्र कोऽपि पठति वा निंश निक्ष निन्दाम् इत्यनेन उपसर्गस्थात् निमित्तात् परेषां निंस निक्ष निन्द इति धातूनां नस्यणः वा स्यात् एते धातवः णोपदेशाः णिसि णिक्ष णिदि परन्तु विकल्पेन णत्वं भवति अतः णत्वसहित रूपमपि साधु णत्वरहित रूपमपि साधु समस्तपदे समासे अस्तु पठतु भवान् पठतु तदपि समस्तपदे समासे संयुक्तपदे असमासे निंस एग्जाम्पल उदाहरण प्रणीसनं प्रणिंसनं प्रणिस्ते प्रणिंस्ते निक्ष निक्ष प्रणिक्षणं प्रणिक्षणं प्रणिक्षति प्रणिक्षति निंद प्रणिन्दनं प्रणिन्दनं प्रणिन्दति प्रणिन्दति परिनिन्दनं परिनिन्दनं परिनिन्दति परिनिन्दति to blame धातवः त्रयः धातवः सन्ति निम्स् इति धातुः अस्ति निक्ष् इति अस्ति निन्द् इति अस्ति अतः सूत्रे तदेव निंस इत्युक्ते निम्स् धातुः निक्ष इत्युक्ते निक्ष् धातुः निन्दां निन्द् इत्युक्ते निन्द् धातुः एतेषु धातुषु किं भवति णत्वं विकल्पेन भवति वयं पूर्वं सूत्रे दृष्टवन्तः णत्वं नित्यं भवति इति अतः एकमेव रूपं किन्तु एतेषु धातुषु णत्वं विकल्पेन भवति इत्युक्ते णत्वं रहितरूपमपि भवति णत्वं सहितरूपमपि भवति रूपद्वयम् अस्ति अतः णत्वं विकल्पेन भवति एतेषु धातुषु अत्र पश्यतु तत्र निम्स् इति धातुः अस्ति चेत् तस्य मूलधातुः निसि निक्ष् इत्युक्ते तस्य मूलधातुः निक्ष निन्द् इत्युक्ते तस्य मूलधातुः निदि तत्र नकारादयः एव आदौ वयं किं द्रष्टव्यं तत्र उपसर्गे निमित्तवर्णः अस्ति वा प्र इति उपसर्गः अस्ति तत्र निमित्तवर्णः अस्ति तत्रापि तादृशमेव उपसर्गः प्र एव संयुक्तपदे अपि तत्रापि निमित्तवर्णः रेपः अस्ति तदनन्तरं धातुः नकारादयः वा धातुः दन्तव्य नकारादयः वा इति पश्यन्तु तत्र दन्तव्य नकारः एव अस्ति सर्वेषु धातुषु प्रथमः वर्णः अतः दन्तव्य नकारादयः एव तदनन्तरं मूलधातुः किम् अस्ति तत्र मूर्धन्य नकारादयः वा इति पश्यन्तु तत्र मूर्धन्य नकारादयः एव सर्वेषु धातुषु अपि तादृशमेव तत्र निम्स् इत्यस्य मूलधातुः निसि तत्र प्रथमः वर्णः मूर्धन्य नकारः एव तादृशमेव अन्येषु धातुषु अपि अतः णत्वं तत्र भवति किन्तु नित्यं न भवति विकल्पेन भवति किमर्थं विकल्पेन इत्युक्ते तत्र सूत्रमेव अस्ति तादृशम् एतेषु वा इत्युक्ते किं वा इति अस्ति चेत् तत्र विकल्पेन भवति इति सूचयति कुत्रापि सूत्रे वा इति अस्ति चेत्
तत्र विकल्पेन भवति इति अर्थः। अतः वा निंस निक्ष निन्दाम् इत्युक्ते एतेषु धातुषु नत्वं भवति किन्तु विकल्पेन भवति, अतः रूपद्वयं भवति। किमपि संशयः अस्ति वा? अस्ति चेत् पृच्छन्तु। So before we saw, we had the Murdanya Nakaradaya Dhatavah, 35 dhatus are there. So in the 35 dhatus, 3 dhatus are also included. Kintu in these 3 dhatus, it happens, Natvam happens optionally. So in all 35 dhatus, it happens, Natvam happens. But among those, in these 3 dhatus, it happens optionally. विकल्पेन भवति। अग्रे सरेम वा? इदानीं निषेधसूत्रम्। सो एतावता वयं विधिसूत्रस्य विषये पठितवन्तः। निषेधः इत्युक्ते अपवादः। अपवादः इत्युक्ते नत्वं कुत्र न भवति, केषु धातुषु नत्वं न भवति। यद्यपि तत्र निमित्तवर्णः अस्ति, यद्यपि तत्र अव्यवधायकवर्णः अस्ति, तदापि नत्वं न भवति। कुत्र न भवति, केषु धातुषु न भवति? नशेः शान्तस्य। कोऽपि पठति वा? प्रशांत महोदय, नो चेत् नशेः शान्तस्य। नशेः शकारान्तस्य णकारादेशो न भवति, नश् धातोः प्रसंगः। वस्तुतः नश् धातुः णोपदेशः नशं, परन्तु यदा नश् धातोः परिवर्तनं भूत्वा शकारान्तः भवति यथा नश्, तदा यद्यपि णोपदेशः तथापि नत्वं निषिद्धं स्यात्। अत्र नश् इति धातुः अस्ति, किन्तु तत्र शकारादेशः भवति। कुत्र शकारादेशः भवति इति वयं पश्यामः चेत् तत्र प्रयोगः नश् इति आदौ भवति एव। अत्र उपसर्गे रेपः अस्ति, धातुः अपि दन्तव्य नकारादयः अस्ति, तस्य मूलधातुः अपि नश इति अस्ति, तत्रापि मूलधातौ अपि मूर्धन्य नकारादयः एव अस्ति, किन्तु तथापि नत्वं न भवति। कदा न भवति? अत्र प्रणश्यति इति भवति, किन्तु यदा वयं तवतु न त प्रत्यय योजयामः, तस्मिन् समये नष्टः इति भवति। शकारस्य स्थाने शकारादेशः भवति। यदा शकारादेशः भवति तत्र नत्वं न भवति। शकारस्य स्थाने शकारादेशः भवति चेत् तदा नत्वं न भवति। अतः एव नशेः शान्तस्य इत्युक्ते नश् धातौ यदा शकारस्य शकारादेशः भवति तत्र तस्मिन् समये नत्वं न भवति। तदपि अन्ते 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 नश् शान्तस्य इत्युक्ते शकारादेशः अन्ते एव भवति। नश् इति अस्ति धातुः, अन्ते एव शकारः अस्ति, तस्मिन् स्थाने शकारादेशः भवति, अतः नत्वं न भवति। यदा वयं त प्रत्यय योजयामः
तस्मिन् समये एव एतादृशं भवति इति कारणेन तत्र नत्वं न भवति। सामान्यतया यदा वयं लकाररूपं योजयामः तत्र किमपि समासा नास्ति, समस्या नास्ति, तत्र नत्वं भवति एव, प्रणश्यति इति। किन्तु यदा वयं कृत् प्रत्ययः क्ता प्रत्ययः योजयामः तस्मिन् समये एव एतादृशं शकारादेशः भवति इति कारणेन तत्र नत्वं न भवति। अतः कृत् प्रत्ययः यदा वयं क्ता प्रत्ययः योजयामः तत्र तस्मिन् समये शकारादेशः भवति इति कारणेन तत्र नत्वं न भवति। प्रनष्टः एव परिनष्टः एव। What is the meaning of parinashyati? Meaning of parinashyati? नाशनं भवति. Pranashyati also? Causes the nasha to happen. Buddhinashat pranashyati. Buddhinashat pranashyati. Meaning is same, pranashyati and parinashyati. Pretty much. Pari ityukte like around iti arthah bhavati सामान्यतया, परिणश्यति। किमपि संशयः अस्ति वा? अतः एतत् सूत्रं निषेधसूत्रं। निषेधसूत्रम् इत्युक्ते तत्र नत्वं न भवति। So only one case. And sha, like it changes to sha because of shrutvam, like sandhi. Is it? No, there is anyat sutram asti for sha to sha happen. Then ta there comes because of the sandhi sutram. Shtunashtuhu. Yeah, but for shakara to shakara conversion happens because of the anyat sutram. You can always go and see in Ashtadhyayi Mahodaya. Ekanimisham. Darshayami. So you always go to the Ashtadhyayi and atra nashiti dhatuhu tadanantram tasya krudanta rupam kim iti pashyantu tatra krudante vayam pashyamah chet इदानीं वयं ता प्रत्ययः नष्ट इति भवति। तत्र पश्यतु शकारस्य स्थाने शकारादेशः भवति। केन सूत्रेण? तत्र व्रश्च ब्रश्च जसृजस् मृजय जरा जब्रा जच्छाम शः। सो एतत् सूत्रं किम् इति अनन्तरं दृष्ट्वा पश्यतु। एतेन सूत्रेण एव तत्र शकारादेशः भवति। तत्र टकारः ष्टुनाष्टुः इति सन्धिसूत्रं सन्धिकारणेन तत्र भवति। So here if you go and see the explanation is there in both in Sanskrit also in so this is the main thing. Shakaranta shabdanam च जलि परे तथा च पदान्ते शकारादेशः भवति. So jal it's a pratyahara, right? Jal varnaha. Then so you have to look for ke varnaha jal varne bhavanti. Saha varnaha pare asti va iti pashyantu. Tadanantram padante eva shakaradeshah bhavati chet tada eva नत्वस्य कार्यं न भवति। अतः एव तत्र सूत्रे एव अस्ति किल श पदान्तस्य इति। So only if you have the shakara and the end of the pada तत्र शकारादेशः भवति चेत् तत्र नत्वं न भवति इति अर्थः। So शान्तस्य antah is a very important terminology there. So you have to look only when for the end of the letter
shakara is there and tasmin sthane shakara adeshah bhavati chet tatreva natvam na bhavati iti arthah. प्रत्यय अतः नशेः शान्तस्य इति एकं निषेधसूत्रं. तदनन्तरं यदा वयं कृत् प्रत्ययः योजयामः, पूर्वमेव वयं कानिचनानि उदाहरणानि दृष्टवन्तः. इदानीं एकमपि उदाहरणं पश्यामः. अतः कृत् अचः इत्युक्ते कृति अचः. कोऽपि पठति वा एतस्य सूत्रस्य अर्थः कः इति? कृति अचः उपसर्गात् निमित्तात् परस्य अचः उत्तरस्य कृतस्थस्य नस्य णत्वं स्यात्. अत्र निमित्तम् उपसर्गे कार्यं कृत् प्रत्यये एव न अन्यत्र. नकारात् साक्षात् पाक् च अच् वर्णः भवेत्. प्रथम ल्युट् प्रत्ययः प्र अधिकं या अधिकं अन् प्रयाण प्रयाण प्रयाणम् अकारान्तः नपुंसक. एवमेव परिमाण प्रमाण परियाण. धन्यवादः महोदय. अतः कृति अचः इत्युक्ते अतः कृत् प्रत्ययः, कृत् प्रत्यये अच् वर्णः अस्ति वा, अच् वर्णः कुत्र अस्ति वा इति द्रष्टव्यं. तत्र नकारात् पूर्वम्. अत्र अन इति अस्ति, ल्युट् प्रत्ययः अन इति अस्ति, अत्र नकारः अस्ति, तस्मात् पूर्वम् अच् वर्णः अस्ति वा. नकारात् साक्षात् प्राक् च अच् वर्णः भवेत्. साक्षात् प्राक् इत्युक्ते तत्र मध्ये अन्ये किमपि न वर्णः भवितव्यं, केवलम् अच् वर्णः एव तत्र भवति चेत्. नकारात् पूर्वं किमपि स्वरः, किमपि अच् वर्णः अस्ति चेत् तत्र एव नत्वं भवति. अत्र आदौ उपसर्गे निमित्तवर्णः अस्ति वा इति पश्यन्तु. प्र इति उपसर्गः, तत्र निमित्तवर्णः रेपः अस्ति. तदनन्तरम् अत्र या धातुः नकारादयः धातुः नास्ति, अतः नत्वं तत्र न भवति एव. किन्तु प्रत्यये, तत्र प्रत्यये नकारः अस्ति, प्रत्यये नकारः अस्ति, तस्मात् पूर्वमपि स्वरः एव अस्ति, अतः तत्र नत्वं भवति. उपसर्गात् निमित्तात् परस्य अचः उत्तरस्य कृत्स्थस्य नस्य नत्वं स्यात्. So you have to see for the उपसर्ग निमित्तवर्णः अस्ति वा. तदनन्तरम् अच् वर्णः कुत्र अस्ति, तत्र अच् वर्णः प्रत्यये अस्ति, नकारात् पूर्वं तत्र स्वरः अस्ति चेत्, अच् वर्णः अस्ति चेत् तदा णत्वं भवति. So in the first case we saw with the dhatu starting with nakara, but not all the dhatus are starting with nakara. Only 35 dhatus are there that start with the nakara. Then we have 8 dhatus where the mula dhatu is not nakaradayah. So altogether if we see the nakaradayah, dantavya nakaradayah dhatavah, we have like 43 dhatus are there. But in dhatu pata we have close to 2000 dhatus. Then what will happen in their case, where the natvam will happen in their case? So that the natvam happens in the pratyaya, that too in the krit pratyaya it happens. And krit pratyaya also there is a condition, kriti achah, ityukte there has to be a swara letter before the nakara.
यदा नकारात् साक्षात् प्राक् च अच् वर्णः भवेत् तस्मिन् समये नत्वं भवति। अतः तत्रापि तादृशमेव। अत्र केवलं या योगः अन यान इति भवति, तदनन्तरं निमित्तवर्णः अस्ति, मध्ये वर्णाः सर्वे अपि अव्यवधायकवर्णाः एव, यकारः आकारः, अतः नत्वं भवति। अतः प्रयाणं सुप्रत्ययः योजयित्वा प्रयाणम् इति भवति। and always ludanta roopam will have only a napumsakalinga roopam. So like how we have patanam, karanam, shravanam, these are all ludanta roopas. So always ludantam will end with a napumsakalingam padam, makara only to ends with. So it is always a akaranta napumsakalinga roopam. So its roopani will be like how we have for pala shabda. Prayanam, prayane, prayanani. We have the vibhakti roopani, right? It will be like that only for prayanam. So lut is one krit pratyayah. Tadanantaram shanach ityapi ekah pratyayah asti. Tatrapi kim bhavati atra pra iti upasargah asti, ya iti asti. Yam vishe itanim chinta mastu. Kintu like we have na the shanach pratyaya will always be like vandamana, kampamana, right? So ya is a dhatu here and yam ana iti asti. Tatra ana eva tatra pratyayah, tatrapi nakarah asti, tasmat purvam swaraha akarah eva asti, atah prayayamana prayayamana iti bhavati. Pullinge paryayamanah, strilinge paryayamana, napumskalinge paryayamanam. Trishu lingeshu api rupani bhavanti shanach pratyये. एवमेव अत्र प्रा इति उपसर्गः अस्ति चेत् प्रभायमान, परि इति अस्ति चेत् परिभायमान. And this is a different dhatu. It's not the same dhatu as ya. We have a different dhatu there, bha dhatu. Aniyar pratyaya, tatrapi aniyar iti asti. Tatra nakarat purvam akarah eva asti. Atah tatrapi natvam bhavati. Atra upasarge nimitta varnah repah asti. Dhatuhu ya dhatuhu aniyar iti pratyayah. Tad yojayitva prayaniya iti bhavati yadau. Tadanantaram prayaniya. Tatrapi trishu lingeshu rupani bhavanti. प्रयाणीयः, प्रयाणीया, प्रयाणीयम्. अतः केवलं लुडन्ते एव एकमेव रूपं नपुंसकलिङ्गरूपं शानच् अनियत्. तत्र त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति. तत्रापि मा इति धातुः योजयामः चेत् परिमाणीय इति भवति, रूपं सिद्ध्यति. किमपि संशयः अस्ति वा? अन्ये कृत्प्रत्ययाः अपि सन्ति, किन्तु अहं केवलं प्रसिद्धप्रत्ययाः एते एव अहं स्वीकृतवती. अतः एव लुट् शानच् अन्यत् स्वीकृतवती. तदनन्तरम् अन्यत् सूत्रमपि निषेधसूत्रमेव. कोऽपि पठति वा? न भाभू पूक मिगमिप्या इ वेपाम्. क्षम्यतां महोदय, एतद् दृष्ट्वा न इति पठतु, तदनन्तरम् एतादृशं भवति. अत्र सप्तधातवः सन्ति. न अव्ययम् भा भू पू कमि गमि प्यायी वेपाम् एभ्यः
कृत्स्थस्य नस्यणो न स्यात् इत्येतेषां धातूनाम् उपसर्गस्थात् निमित्तादुत्तरस्य कृत्स्थस्य नकारस्य णकारादेशो न भवति। इदं सूत्रं कृत्यचः इत्यस्य बाधकं भा टू शाइन, प्रभानं परिभानं, भू टू बी, प्रभवनं परिभवनं, पू टू प्यूरिफाई, प्रपवनं परिपवनं, कमी टू बी ब्रिलियंट, प्रकमनं परिकमनं, गमी टू गो, प्रगमनं परिगमनं, प्यायी टू इंक्रीज, प्रप्यायनं परिप्यायनं, वेप टू शेक, प्रवेपनं परिवेपनं। धन्यवादः महोदय। गतसूत्रे वयं दृष्टवन्तः नत्वं भवति कृत् प्रत्ययः अस्ति चेत् नकारात् पूर्वं स्वरः अस्ति चेत् तत्र नत्वं भवति इति। किन्तु एतेषु धातुषु तादृशं न भवति। यद्यपि तत्र उपसर्गे निमित्तवर्णः अस्ति चेदपि, यद्यपि मध्ये अव्यवधायकवर्णाः भवति चेदपि, यद्यपि तत्र प्रत्ययः अतः लुट् प्रत्ययः एव अस्ति, लुट् प्रत्ययः नकारः अस्ति, तस्मात् पूर्वम् अकारः अस्ति, स्वरः एव अस्ति, किन्तु तथापि नत्वं न भवति। अतः पूर्वसूत्रस्य अपवादः एतत् सूत्रम्, the exception of the previous sutra. In previous sutra we saw when we have in the krit pratyaya before nakara any swara is there, natvam will happen. But here, even though we have the nakara in the krit pratyaya, even though we have swara before that, natvam does not happen here in these seven dhatus. So these are the seven dhatus in which natvam will not happen, in spite of having nimitta varna in the upasarga, in spite of having nakara in the krit pratyaya, in spite of having nakarat purvam swaraha, still natvam does not happen. अतः एतेषु धातुषु नत्वं कदापि न भवति कृत् प्रत्यये नकारः अस्ति चेदपि, तस्मात् पूर्वं स्वरः अस्ति चेदपि, मध्ये अव्यवधायकवर्णाः सन्ति चेदपि नत्वं न भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु। So now you have to filter out like this. First you have to filter out the Moola Dhatuhu Nakaradayah Dhatavah. 35 dhatus are there. In those cases Natvam Bhavati iti. Then we had like 8 dhatus where the Moola Dhatu is Nakaradayah. Is not, it's Kevalam Nakaradayah Nasti Tatra in 8 dhatus. So there also Natvam does not happen. And here in these 7 dhatus also natvam does not happen. So leaving all these 7 dhatus and the 8 dhatus from nakaradayah, altogether 15 dhatus. Leaving those 15 dhatus, we have to see in the next rest of the dhatus natvam happens or not when we add the krit pratyaya. That is the important thing there. When we add the krit pratyaya, tatra nakarah krit pratyaya asti va iti drashtavyam. Only when we have the nakara there in the pratyaya, natvam can happen. So then before nakara, you have to see whether we have only the swara, only the achvarna is there. Then only natvam happens. किमपि संशयः अस्ति वा? And then there were three like which had and
there were three, no? Nikshi. Tatra vikalpena we did. natvam bhavati. It's not like natvam does not happen there. There it happens optionally. So it doesn't come under the Nisheda Sutram. It's a Vidhi Sutram. Natvam will happen there, but it happens optionally. But in these cases, Natvam does not happen. Nisheda Sutram ityukte Natvam does not happen there. So, if you see, in this Sutram also the Natvam does not happen. Like that, one more Nisheda Sutram. Nashehe Shantasya. Tatrapi Natvam na bhavati. So that is also a Nisheda Sutram. This is also Nashehe Shantasya is also a Nisheda Sutram. And we also had one more Sutram, Na Padantasya. So if you see in the main thing there, you can see which is the Vidhi Sutram, which is the Nisheda Sutram. So all these 8 are Vidayaka Sutrani. Tatra Natvam Bhavati. Keshuchit Sutreshu Tatra Natvam Vikalpena Bhavati. Kintu Tatra Natvam Na Bhavati. In these 3 Sutram, Natvam does not happen at all. Not even optionally. There is no chance of Natvam happening there. So that is the difference between the Vidayaka Sutram and Nisheda Sutram. Any other doubt? So if you have any doubt, you can ask. So I think with this we are done. We saw this one also. So Sarveshu Lakareshu Natvam Bhavati Eva. Kintu aham kevalam lat lakara rupani eva svikritavati. Kintu it can happen in other lakaras also. Like lang lakare, lat lakare, sarveshu lakareshu api bhavati eva natvam. So if you don't have any doubt, we can stop here. Kimapi samshayah asti va? Pranodati. And yeah, I couldn't get examples this time, but Ashtadhyayi gatva kripaya pashyantu. Tatra pranudati iti asti chet tatra kimapi udaharanam tatra asti va iti tatra gatva pashyantu. Udaharanatam shamyatam. Yeah, it's getting little late. Eka nimisham. Nam dhatu eva svikurmaha. It's a very common dhatu. So atra upasargah pra tatra yojayatu. Tasya rupani siddhyati. Tadanantaram can see whether in upasarga chandrika you have any of the examples. Tatra upasarge chandrika tatra you'll have like this. So kutra asti gitayam asti va. Namya pranidhaya kayam. Tantra. This is what I had figured out. Kasam. Vishwarupa darshanam. अतः तत्र सर्वेषु धातुषु एतादृशं वयं द्रष्टुं शक्नुमः. अतः कृपया गत्वा पश्यन्तु. तत्र किमपि धातु स्वीकृत्य तस्य उपसर्गरूपाणि किम् इति पश्यन्तु. उपसर्गात् चन्द्रिकायाम् उदाहरणानि सन्ति. स्थगयामः वा? So we are done with Natvam. Next class we can start with Chandas. Next class? Chandas. Chandah. Okay.
सो कोऽपि प्रार्थनाश्लोकं वदति वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्युर्मा अमृतं गमय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। गुरुभ्यो नमः। हरि ओम। धन्यवादः महोदय. Sorry it got little delayed. क्षम्यताम्. धन्यवादः भगिनि. राम राम. धन्यवादः. धन्यवादः। धन्यवादः.